श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् एकपञ्चाशत् सर्गः इत्युक्तः। क्रोधतां राक्षः तप्तकाञ्चनकुण्डलः राक्षसेन्द्रः अभिदुद्राव पथगेन्द्रम् अमर्शनः स सम्प्रहारः तुमुलः तयोः तस्मिन् महामृधे बभूव वात्थ उद्धूतयोः मेघयोः गगने यथा तद्बभूव अद्भुतं युद्धं गृध्रराक्षसयोः तदा सपक्षयोः माल्यवतोः महापर्वतयोः इव ततो नालीकनाराचैः तीक्ष्णाग्रैश्च विकर्णिभिः अभ्यवर्षद्महाघोरैः गृध्रराजं महाबलं स तानि शरजालानि गृध्रः पत्ररथेश्वरः जटायुः प्रतिजग्राह रावण अस्त्राणि संयुगे तस्य तीक्ष्णनखाभ्यां तु चरणाभ्यां महाबलः चकार बहुधा गात्रे व्रणान् पदकसत्तमः अथ क्रोधादशग्रीवः जग्राह दशमार्गणान् मृत्युदण्डनिभान् घोरान् शत्रोः निधनकाङ्क्षया स तैः बाणैः महावीर्यः पूर्णमुक्तैः अजिह्मगैः बिभेद निशितैः तीक्ष्णैः गृध्रं घोरैः शिलीमुखैः स राक्षसरथे पश्यन् जानकीं बाष्पलोचनाम् अचिन्तयित्वा बाणांस्तान् राक्षसं अभिद्रवत् ततो अस्य सहशरं चापमुक्ता मणिविभूषितं चरणाभ्यां महातेजा बभञ्च पतगोत्तमः ततो अन्यदनुराधाय रावणः क्रोधमूर्छितः ववर्ष शरवर्षाणि शतशो अथ सहस्रशः शरैः आवारितः तस्य संयुगे पतगेश्वरः कुलायम् अभिसम्प्राप्तः पक्षिवच्छ बभौ तदा स तानि शरजालानि पक्षाभ्यां तु विधूयः चरणाभ्यां महातेजा बभञ्च अस्य महद्दनुः तच्च अग्निसदृशं दीप्तं रावणस्य शरावरं पक्षाभ्यां च महातेजा व्यधुनोत् पदगेश्वरः काञ्चन उरच्छदान् दिव्यान् पिशाचवदनान् खरान् तांश्च अस्य जवसम्पन्नान् जगान समरे बली अथ त्रिवेणुसम्पन्नं कामगम्य पावक अर्चिषम् मणिसोपानचित्रांगं बभञ्जस महारथं पूर्णचन्द्रप्रतीकाशं चक्रं च व्यजनैः सह पातयामास वेगेन ग्राहिभिः राक्षसैः सह सारथेः च अस्य वेगेन तुण्डेन च महर्षिरः पुनः व्यपहनत् श्रीमान् पक्षिराजः महाबलः स भग्नधन्वा वीरतः हत अश्वः हतसारथिः अङ्केन आदाय वैदेहीं पपात भुवि रावणः दृष्ट्वा निपतितं भूमौ रावणं भग्नवाहनं साधु साधु इति भूतानि गृध्रराज अपूजयन् परिश्रान्तं तु तं दृष्ट्वा जरया पक्षियूतपम् उत्पपात पुनः हृष्टः मैथिलीं गृह्य रावणः तं प्रहृष्टं निधाय अङ्के रावणं जनकात्मजां गच्छन्तं खड्गशेषं च प्रणष्ट हतसाधनं गृध्रराजः समुत्पत्य रावणं समभिद्रवत् सम् आवार्य महातेजा जटायुः इदम् अब्रवीत् वज्र संस्पर्शबाणस्य भार्यां रामस्य रावण अल्पबुद्धे हरसि येना वदाय खलु रक्षसां स मित्रबन्धुः स अमात्यः स बलः स परिच्छदः विषपानं पिपासित इव उदकम् अनुबन्धम् अजानन्तः कर्मणाम् अविचक्षणाः शीघ्रमेव विनश्यन्ति यथा त्वं विनशिष्यसि बद्धः त्वं कालपाशेन क्व गतः तस्य मोक्ष्यसे वधाय बडिशं गृह्य सा आमिषं जलजः यथा न हि जातु दुरादर्शौ काकुस्थौ तव रावण दर्शनं च आश्रमस्य अस्य क्षमिष्येते तु राघवौ यथा त्वया कृतं कर्म भीरुणा लोकगर्हितं तस्कर आचरितः मार्गः न एष वीरनिषेवितः युद्धस्व यदि शूरोऽसि मुहूर्तं तिष्ठ रावण शयिष्यसे हतो भूमौ यथा भ्राता करः तथा परेतकाले पुरुषः यत्कर्म प्रतिपद्यते विनाशाय आत्मनः अधर्म्यं प्रतिपन्नो असि कर्म तत्
पापानुबन्धः वयस्य कर्मणः को नु तत्पुमान् कुर्वीत लोक अधिपतिः स्वयंभूः भगवानपि एवमुक्त्वा शुभं वाक्यं जटायुः तस्य रक्षसः निपपात वृषं पृष्ठे दशग्रीवस्य वीर्यवान् तं गृहीत्वा नखैः तीक्ष्णैः विदधार समन्ततः अधिरूढः गज आरोहः यथा स्याद् दुष्टवारणम् विदधार नखैः अस्य तुण्डं पृष्ठे समर्पयन् केशांश्च उत्पाटयामास नखपक्ष मुखायुधः स तदा गृध्रराजेन क्लिश्यमानः मुहुर्मुहुः स्फुरित ओष्ठः सन् प्राकम्पत च राक्षसः सम्परिष्वज्य वैदेहीं वामेन अङ्केन रावणः तलेन अभिजगाड आर्तः जटायुं क्रोधमूर्छितः जटायुः तमधिक्रम्य तुण्डेन अस्य खगाधिपः वामबाहून् दश तदा व्यपाहरत् अरिन्दमः सञ्चिन्नबाहोः सद्यः वै बाहवः सहसा अभवन् विषज्वालबलियुक्ता वल्मीकात् इव पन्नगाः ततः क्रोधात् दशग्रीवः सीताम् उत्सृज्य वीर्यवान् मुष्टिभ्यां चरणाभ्यां च गृध्रराजम् अपोतयत् ततो मुहूर्तं सङ्ग्रामः बभूव अतुलवीर्ययोः राक्षसानां च मुखस्य पक्षिणां प्रवरस्य च राक्षसानां च मुख्यस्य पक्षिणां प्रवरस्य च तस्य व्यायच्छमानस्य रामस्य अर्थे स रावणः पक्षौ पादौ च पार्श्वौ च खड्गमुद्धृत्य स अचिनत् स छिन्नपक्षः सहसा रक्षसा रौद्रकर्मणा निपपात महागृध्रः धरण्याम् अल्पजीवितः तं दृष्ट्वा पतितं भूमौ शतज आर्द्रं जटायुषम् अभ्यधावत वैदेही स्वबन्धुम् इव दुःखिता तं नीलजीमूतनिकाशकल्पं सपाण्डुर उरस्कम् उदारवीर्यं ददर्श लङ्काधिपतिः पृथिव्यां जटायुषं शान्तमिव अग्निदावं ततस्तु तं पत्ररतं महीतले निपातितं रावणवेगमर्दितं पुनश्च सङ्गृह्य शशिप्रभानना रुरोध सीता जनकात्मजा तदा इत्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे पंचाशत् सर्गः सीतारामाभ्यां नमः। 25 सर्गः सा तु ताराधिपमुखी रावणेन निरीक्ष्य तं गृध्रराजं विनिहतं विललाप सुदुःखिता निमित्तं लक्षणं स्वप्नं शकुनिस्वरदर्शनम् अवश्यं सुखदुःखेषु नराणां परिदृश्यते न नूनं राम जानासि महद्व्यसनम् आत्मनः धावन्ति नूनं काकुस्थ मदर्थं मृगपक्षिणः अयं हि कृपया राम मां त्रातुम् इह सङ्गतः शेते विनिहतः भूमौ मम अभाग्यात् विहङ्गमः त्राहि मामद्य काकुस्थ लक्ष्मण इति वराङ्गना सुसन्त्रस्ता आक्रन्दत् शृण्वतां तु यथा अन्तिके तां क्लिष्टमाल्याभरणां विलपन्तीम् अनाथवत् अभ्यधावत् वैदेहीं रावणः राक्षसाधिपः तां लताम् इव वेष्टन्तीम् आलिङ्गन्तीं महाद्रुमान् मुञ्च इति बहुशः प्राप तां राक्षसाधिपः क्रोशन्तीं रामेति रामेण रहितां वने जीवित अन्ताय केशेषु जग्राह अन्तक सन्निभः प्रदर्शितायां वैदेह्यां बभूव सराचराचरं जगत्सर्वम् अमर्यादं तपसा अन्धेन संवृतं न वाति मारुतः तत्र निष्प्रभो अभूत् दिवाकरः दृष्ट्वा सीतां परामृष्टां देवः दिव्येन चक्षुषा कृतं कार्यम् इति श्रीमान् व्याजहार पितामहः प्रहृष्टा व्यथिताश्च आसन् सर्वे ते परमर्षयः दृष्ट्वा सीतां परामृष्टां दण्डकारण्यवासिनः रावणस्य विनाशं च प्राप्तं बुद्ध्वा यदृच्छया स तु तां रामेति विरदतीं लक्ष्मण इति च जगाम आदाय च आकाशं रावणः राक्षसेश्वरः तप्त आभरणवर्णाङ्गी पीतकौशेयवासिनी रराजराजपुत्री तु विद्युत्सौदामिनी यथा उद्धूतेन च वस्त्रेण तस्याः पीतेन रावणः अधिकं परिबभ्राज
दीप्त इव अग्निना तस्या परमकल्याण्याः ताम्राणि सुरभीणि च पद्मपत्राणि वैदेह्याः अभ्यकीर्यन्त रावणं तस्याः कौशेयमुद्धूतम् आकाशे कनकप्रभं बभौ वादित्यरागेण ताम्रम् अभ्रमिव आतपे तस्याः तद्विमलं वक्त्रम् आकाशे रावण अङ्कगं नरराज विना रामं विनालम् इव पङ्कजं बभूव जलदं नीलं वित्वा चन्द्रैव उदितः सुललाटं सुकेशान्तं पद्मगर्भ अर्भम् अव्रणम् शुक्लैः सुविमलैः दन्तैः प्रभावद्भिः अलङ्कृतं तस्याः सुनयनं वक्त्रम् आकाशे रावण अङ्कगं रुदितं अपमृष्ट अस्रं चन्द्रवत् प्रियदर्शनं सुनासं चारुताम्र ओष्ठम् आकाशे हाटकप्रभं राक्षसेन्द्रसमादूतं तस्याः तद्वदनं शुभं शुशुभे न विना रामं दिवा चन्द्र इव उदितः सा हेमवर्णा नीलाङ्गं मैथिली राक्षसाधिपं शुशुभे काञ्चनी काञ्ची नीलं गजम् इव आश्रिता सा पद्मपीता हेमाबा रावणं जनकात्मजा विद्युद्गणम् इव आविश्य शुशुवे तप्तभूषणा तस्या भूषणघोषेण वैदेह्याः राक्षसेश्वरः बभूव विमलः नीलः स घोष इव तोयदः उत्तम अङ्गच्छुता तस्याः पुष्पवृष्टिः समन्ततः सीताया ह्रियमाणायाः पपात धरणीतले सा तु रावणवेगेन पुष्पवृष्टिः समन्ततः समादूता दशग्रीवं पुनरेव अभ्यवर्तत पुष्पाणां दारा वैष्णवण अनुजं नक्षत्रमाला विमला मेरुं नगमिव उन्नतं चरणान्नूपुरं भ्रष्टं वैदेह्याः रत्नभूषितं विद्युत्मण्डलसङ्काशं बभात धरणीतले तरुप्रबालरक्ता सा नील अङ्गं राक्षसेश्वरं प्रशोभयत वैदेही गजं कक्ष्येव काञ्चनी तां महा उल्कामिव आकाशे दीप्यमानां स्वतेजसा जहार आकाशमाविश्य सीतां वैष्णव अनुजः तस्याः तानि अग्निवर्णानि भूषणानि महीतले स घोषाणि अवशीर्यन्त क्षीणाः तारा इव अम्बुरात् तस्याः स्तनान्तरात् भ्रष्टः हारः ताराधिपद्युतिः वैदेह्याः निपतन् भाति गंगा इव गगनच्युता उत्पातवात अभिरता नाना द्विजगणायुधा माभैः इति विदूत अग्राः व्याजगृह इव पादपाः नलिन्यः ध्वस्तकमलाः त्रस्तमीनजलेचराः सखीमिव गत उत्साहं शोचन्तीम् इव स्म मैथिलीं समन्तात् अभिसम्पत्य सिंहव्याघ्रमृगद्विजाः अन्वदावन् तदा रोषात् सीता छाय अनुगामिनः जलप्रपात अस्रमुखाः शृङ्गैः उच्छ्रितबाहुभिः सीतायां ह्रियमाणायां विक्रोशन्ति इव पर्वताः ह्रियमाणां तु वैदेहीं दृष्ट्वा दीनः दिवाकरः प्रविध्वस्तप्रभः श्रीमान् आसीत् पाण्डुरमण्डलः नास्ति धर्मः कुतः सत्यं न आर्जवं न आनृशंसथा यत्र रामस्य वैदेहीं सीतां हरति रावणः इति भूतानि सर्वाणि गणशः पर्यदेवयन् वित्रस्तकाः दीनमुखाः रुरुदुः मृगपोतकाः उद्वीक्ष्य नयनैः भयादिव विलक्षणैः सुप्रवेपित गात्राश्च बभूवुः वनदेवताः विक्रोशन्तीं दृढं सीतां दृष्ट्वा दुःखं तथागतां तां तु लक्ष्मण राम इति क्रोशन्तीं मधुरस्वराम् अवेक्षमाणां बहुशः वैदेहीं धरणीतलं स ताम् आकुलकेशान्तां विप्रमृष्ट विशेषकां जहार आत्मविनाशाय दशग्रीवः मनस्विनीं
ततस्तु सा चारुदती शुचिस्मिता विना कृता बन्धुजनेन मैथिली अपश्यति राघवलक्षणौ उभौ विवर्णवक्त्रा भयभारपीडिता। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 52 सर्गः। सीतारामाभ्यां नमः। 53 सर्गः। कम् उत्पतन्तं तं दृष्ट्वा मैथिली जनकात्मजा दुःखिता परम उद्विग्ना भये महतिवर्तिनी रोषरोदन ताम्राक्षी भीमाक्षं राक्षसाधिपं रुदती करुणं भीता सीता ह्रियमाणा तम् अब्रवीत् न व्यपत्रपसे नीच कर्मणा अनेन रावण ज्ञात्वा वीरहितां यो मां चोरयित्वा पलायसे त्वया एव नूनं दुष्टात्मन् वीरुणा हर्तुमिच्छता मम अपवाहितः भर्ता मृगरूपेण मायया यो हि माम् उद्यतः त्रातुं सोऽपि अयं विनिपातितः गृध्रराजः पुराणः असौ श्वशुरस्य सखा मम परमं खलु ते वीर्यं दृश्यते राक्षस अधम विश्राव्य नामधेयं हि युद्धेन अस्मि जिता त्वया ईदृशं गर्हितं कर्म कथं कृत्वा न लज्जसे स्त्रियाश्च आहरणं नीच रहिते च परस्य च कथयिष्यन्ति लोकेषु पुरुषाः कर्म कुत्सितं सुनृशंसम् अधर्मिष्टं तव शौठीर्यं मानिनः दिक्थे शौर्यं च सत्वं च यत्त्वया कथितं तदा कुल आक्रोशकरं लोके दिक्थे चारित्रम् ईदृशीं किं शक्यं कर्तुमेवं हि यत् जवेन एव धावसि मुहूर्तमपि तिष्ठत्वं न जीवन् प्रतियास्यसि न हि चक्षुपदं प्राप्य तयोः पार्थिवपुत्रयोः स सैन्यः अपि समर्थः त्वं मुहूर्तम् अभिजीवितुं न त्वं तयोः शरस्पर्शं सोढुं शक्तः कथञ्चन वने प्रज्वलितासि ये इव स्पर्शम् अग्नेः विहङ्गमः साधु कृत्वा आत्मनः पत्यं साधु मां मुञ्च रावण मत्प्रदर्शनसंक्रुद्धः भ्रात्रा सह पतिः मम विदास्यति विनाशाय त्वं मां यदि न मुञ्चसि येन त्वं व्यवसायेन बलात् मां हर्तुमिच्छसि व्यवसायस्तु ते नीच भविष्यति निरर्थकः न हि अहं तम् अपश्यन्तीं प्रभर्तारं विबुधोपमम् उत्सहे शत्रुवशगा प्राणान् धारयितुं चिरं न नूनं च आत्मनः श्रेयः पत्यं वा समवेक्षसे मृत्युकाले यथामर्त्यः विपरीतानि सेवते मुमूर्षूणां तु सर्वेषां यत् पद्यं तन्न रोचते स दूषणकरं युद्धे पश्यामि हि कण्ठे त्वां कालपाशवपाशितं यथा च अस्मिन् भयस्थाने न बिभेषि निशाचर व्यक्तं हिरण्मयान् त्वं हि सम्पश्यसि महीरुहान् नदीं वैतरणीं घोरां रुद्र ओघ विवाहिनीं खड्गपत्रवनं चैव भीमं पश्यसि रावण तप्तकाञ्चन पुष्पां च वैडूर्यप्रवृच्छदां द्रक्ष्यसे शाल्मलीं तीक्ष्णम् आयसैः कण्टकैः चितां न हि त्वाम् ईदृशं कृत्वा तस्य अलीकं महात्मनः धारितुं शक्ष्यसि चिरं विषं पीत्वा एव निर्गृण बद्धः त्वं कालपाशेन दुर्निर्वारेण रावण क्व गतः लप्स्यसे शर्म मम भर्तुः महात्मनः निमेषान्तरमात्रेण विना भ्रातरमाहवे राक्षसा निहता येन सहस्राणि 14 कथं स राघवः वीरः सर्व अस्त्रकुशलः बली न त्वां हन्यात् शरैः तीक्ष्णैः इष्टभार्या अपहारिणम् एतच्च अन्यच्च पौरुषं वैदेही रावण अङ्कगा भय शोकसमाविष्टा करुणं विललापः तदा वृषार्तां बहुचैव भाषिणीं विलापपूर्वं करुणं च भामिनीं जगारपापः तरुणीं विचेष्टतीं नृपात्मजाम् आगतगात्रवेपतुः। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 53 सर्गः। सीतारामाभ्यां नमः।
चतुष्पञ्चाशत् सर्गः ह्रियमाणा तु वैदेही कञ्चित् नाथम् अपश्यति ददर्श गिरिशृङ्गस्तान् पञ्चवानरपुङ्गवान् तेषां मध्ये विशालाक्षी कौशेयकनकप्रभम् उत्तरीयं वरारोहा शुभानि आभरणानि च मुमोच यदि रामाय शंसेयुः इति भामिनी वस्त्रमुत्सृज्य तन्मध्ये निक्षिप्तं सगभूषणं सम्भ्रमातु दशग्रीवः तत्कर्म च न बुद्धवान् पिङ्गाक्षाः तां विशालाक्षीं नेत्रैः अनिमिषैरिव विक्रोशन्तीं तदा सीतां ददृशुः वानरोत्तमाः स च पम्पाम् अतिक्रम्य लङ्काम् अभिमुखः पुरीं जगाम मैथिलीं गृह्य रुदतीं राक्षसेश्वरः तां जगार सुसंहृष्टः रावणः मृत्युमात्मनः उत्सङ्गेन एव भुजगीं तीक्ष्णदंष्ट्रां महाविशां वनानि सरितः शैलान् सरांसि च विहाय सा क्षिप्रं अतीयाय शरश्चापात् इव च्युतः तिमि नक्रनिकेतं तु वरुणालयम् अक्षयं सरितां शरणं गत्वा अतीयाय सागरं सम्भ्रमात् परिवृत्त ऊर्मि रुद्धमीनमहोरगः वैदेह्यां ह्रियमाणायां बभूव वरुणालयः अन्तरिक्षगता वाचः ससृजुः चारणाः तदा एतदन्तः दशग्रीव इति सिद्धाः तदा अब्रुवन् स तु सीतां विचेष्टन्तीम् अंखेन आदाय रावणः प्रविवेश पुरीं लङ्कां रूपिणीं मृत्युम् आत्मनः सः अभिगम्य पुरीं लङ्कां सुविभक्त महापथां सम्रूढकक्ष्यां बहुलां स्वम् अन्तःपुरम् आविशत् तत्र ताम् असितापाङ्गीं शोकमोहसमन्वितां निददे रावणः सीतां मयोमायाम् इव आसुरी अब्रवीच्च दशग्रीवः पिशाचीः घोरदर्शनाः यथा न येनां पुमान् स्त्री वा सीतां पश्यति असम्मतः मुक्तामणि सुवर्णानि वस्त्राणि आभरणानि च यद्यत् इच्छे तदैव अस्या देयं मत्शब्दतः मच्छन्दतः यथा या च वक्ष्यति वैदेहीं वचनं किञ्चित् अप्रियम् अज्ञानाद् यदि वा ज्ञानात् न तस्या जीवितं प्रियं तथा उक्ता राक्षसीः तास्तु राक्षसेन्द्रः प्रतापवान् निष्क्रम्य अन्तःपुरात् तस्मात् किं कृत्यम् इति चिन्तयन् ददर्श अष्टौ महावीर्यान् राक्षसान् पिशिताशनान् स तान् दृष्ट्वा महावीर्यः वरदानेन मोहितः उवाच तानिदं वाक्यं प्रशस्य बलवीर्यतः नानाप्रकरणाः क्षिप्रमितः गच्छत सत्वराः जनस्थानं हतस्थानं भूतं पूर्वं करालयं तत्र आस्यतां जनस्थाने शून्ये निहतराक्षसे पौरुषं बलमाश्रित्य त्रासम् उत्सृज्य दूरतः बहुसैन्यं महावीर्यं जनस्थाने निवेशितं स दूषणकरं युद्धे निगतं रामसायकैः ततः क्रोधः मम अपूर्वः धैर्यस्य उपरि वर्धते वैरं च सुमहज्जातं रामं प्रति सुदारुणं निर्यातयितुम् इच्छामि तच्च वैरं महारिपोः न हि लप्स्यामि अहं निद्राम् अहत्वा संयुगे रिपुं तं तु इदानीम् अहं हत्वा करदूषणघातिनं रामं शर्म उपलप्स्यामि धनं लब्ध्वा इव निर्धनः जनस्थाने वसद्भिस्तु भवद्भिः राममाश्रिता प्रवृत्तिः उपनेतव्या किं करोति इति तत्त्वतः अप्रमादाच्च गन्तव्यं सर्वैः एव निशाचरैः कर्तव्यः च सदा यत्रः राघवस्य वधं प्रति युष्माकं तु बलं ज्ञातं बहुशः रणमूर्धनि अतश्च अस्मिन् जनस्थाने मया यूयं निवेशिताः ततः प्रियं वाक्यमुपेते राक्षसाः महार्तम् अष्टौ अभिवाद्य रावणं विहाय लङ्कां सहिताः प्रतस्थिरे यतः जनस्थानम् अलक्ष्य दर्शनाः ततस्तु सीतामुपलभ्य रावणः सुसम्प्रहृष्टः परिगृह्य मैथिली प्रसज्य रामेण च वैरमुत्तमं बभूव मोहात् मुदितः स रावणः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 54 सर्गः सीतारामाभ्यां नमः।
पञ्चपञ्चाशत् सर्गः सन्दिश्य राक्षसान् घोरान् रावणः अष्टौ महाबलान् आत्मानं बुद्धिवैक्लव्यात् कृतकृत्यम् अमन्यत स चिन्तयानः वैदेहीं कामबाणैः प्रपीडितः प्रविवेश गृहं रम्यं सीतां द्रष्टुम् अभित्वरन् स प्रविश्यतु तद्वेश्म रावणः राक्षसाधिपः अपश्यद् राक्षसी मध्ये सीतां दुःखपरायणा अश्रुपूर्णमुखीं दीनां शोकभारावपीडितां वायुवेगैः इव आक्रान्तां मज्जन्तीं नावम् अर्णवे मृगयूतपरिभ्रष्टां मृगीं श्वभिः इव आवृताम् अधोगतमुखीं सीतां ताम् अभ्येत्य निशाचरः तां तु शोकवशात् दीनाम् अवशां राक्षसाधिपः स बलात् दर्शयामास गृहं देवगृहोपमम् हर्म्यप्रासादसम्बादं स्त्रीसहस्रनिषेवितं नानापक्षि गणैः जुष्टं नानारत्नसमन्वितं दान्तकैः तापनीयैश्च स्फाटिकैः राजतैस्तथा वज्रवैडूर्यचित्रैश्च स्तम्भैः दृष्टिमनोरमैः दिव्यदुन्दुभिनिर्घोषं तप्तकाञ्चनभूषणं सोपानं काञ्चनं चित्रमारुरोह तया सह दान्तकाः राजताश्चैव गवाक्षाः प्रियदर्शनाः हेमजाल आवृताश्च आसन् तत्र प्रासादपङ्क्तयः सुधामणिविचित्राणि भूमिभागानि सर्वशः दशग्रीवः स्वभवने प्रादर्शयत मैथिली दीर्घिकाः पुष्करिण्यश्च नानापुष्पसमावृताः रावणः दर्शयामास सीतां शोकपरायणाम् दर्शयित्वा तु वैदेहीं कृष्णं तद्भवनोत्तमम् उवाच वाक्यं पापात्मा सीतां लोभितुम् इच्छया दश राक्षसकोट्यश्च 22 अथ अपराः वर्जयित्वा जरावृद्धान् बालांश रजनीचरान् तेषां प्रभुः अहं सीते सर्वेषां भीमकर्मणां सहस्रम् एकस्य मम कार्यपुरस्सरं स यद् इदं राज्यतन्त्रं मे त्वयि सर्वं प्रतिष्ठितं जीवितं च विशालाक्षि त्वं मे प्राणैः गरीयसि बह्वीनाम् उत्तमस्त्रीणां मम योऽसौ परिग्रहः तासां त्वम् ईश्वरी सीते मम भार्या भव प्रिये साधु किं ते अन्यथा अबुद्ध्या रोचयस्व वचो मम साधु किं ते अन्यथा बुद्ध्या रोचयस्व वचो मे भजस्व मा अभितप्तस्य प्रसादं कर्तुमर्हसि परिक्षिप्ता समुद्रेण लङ्का इयं शतयोजना न इयं दर्शयितुं शक्या स इन्द्रैः अपि सुरासुरैः न देवेषु न यक्षेषु न गन्धर्वेषु न ऋषिषु अहं पश्यामि लोकेषु यो मे वीर्यसमो भवेत् राज्यभ्रष्टेन दीनेन तापसेन पदातिना किं करिष्यसि रामेण मानुषेण अल्पतेजसा भजस्व सीते मामेव भर्ता अहं सदृशः तव यौवनं तु अध्रुवं भीरु रवस्व इह मया सह दर्शने मा कृता बुद्धिं राघवस्य वरानने का अस्य शक्तिः इह आगन्तुम् अपि सीते मनोरथैः न शक्यः वायुराकाशे पाशैः बद्धं महाजवः दीप्यमानस्य वापि अग्रेः गृहीतुं विमलाः शिखाः त्रयाणामपि लोकानां न तं पश्यामि शोभने विक्रमेण नयेद् यः त्वां मद्बाहुपरिपालितां लङ्कायाः सुमगद्राज्यम् इदं त्वम् अनुपालय तत्प्रेष्या मद्विदाश्चैव देवाश्चापि चराचरम् अभिषेकजलक्लिन्ना तुष्टाश्च रमयस्व च दुष्कृतं यत्पुरा कर्म वनवासेन तद्गतं यच्च ते सुकृतं कर्म तस्य इह फलम् आप्नुहि इह सर्वाणि माल्यानि दिव्यगन्धानि मैथिली भूषणानि च मुख्यानि तानि सेव मया सह पुष्पकं नाम शुश्रोणि भ्रातुः वैष्णवनस्य मे विमानं सूर्यसङ्काशं तरसा निर्जितं रणे विशालं रमणीयं च तद्विमानं मनोजवं तत्र सीते मया सार्धं विहरस्व यथा सुखं वदनं पद्मसङ्काशं विमलं चारुदर्शनं शोकार्तं तु वरारोहे न भ्राजति वरानने एवं वदति तस्मिन् सा वस्त्रान्तेन वराङ्गना पिधाय इन्दुनिभं सीता मन्दम् अश्रूणि अवर्तयत् ध्यायन्तीं ताम् इव अस्वस्थां सीतां चिन्ताहतप्रवाम् उवाच वचनं वीरः रावणः रजनीचरः अलं व्रीडेन वैदेही धर्मलोपकृतेन ते आर्षः अयं देवी निष्पन्दः यः त्वाम् अभिभविष्यति
एतौ पादौ मया स्निग्धौ शिरोभिः परिपीडितौ प्रसादं कुरु मे क्षिप्रं वश्यः दासो अहमस्मि ते इमा शून्या मया वाचः शुष्यमाणेन भाषिताः न चापि रावणः काञ्चित् मूर्ध्ना स्त्री प्रणमेतः एवमुक्त्वा दशग्रीवः मैथिलीं जनकात्मजा कृतान्तवशमापन्नः मम इयम् इति मन्यते। इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 55 सर्गः। सीतारामाभ्यां नमः। 56 सर्गः। सा तथा उक्त्वा तु वैदेही निर्भया शोककर्षिता तृणम् अन्तरतः कृत्वा रावणं प्रत्यभाषत। राजा दशरथो नाम धर्मसेतुः इव अचलः सत्यसन्धः परिज्ञातः यस्य पुत्रः स राघवः रामो नाम स धर्मात्मा त्रिषु लोकेषु विश्रुतः दीर्घबाहुः विशालाक्षः दैवतं स पतिः मम इक्ष्वाकूणां कुले जातः सिंहस्कन्दः महाद्युतिः लक्ष्मणेन सह भ्रात्रा यस्ते प्राणान् वदिष्यति प्रत्यक्षं यदहं तस्य त्वया वै दर्शिता बलात् शयिता त्वं हतः संख्ये जनस्थाने यथाकरः स एते राक्षसाः प्रोक्ताः घोररूपा महाबलाः राघवे निर्विशाः सर्वे सुपर्णेन पन्नगा यथा तस्य ज्या विप्रमुक्ताः ते शराः काञ्चनभूषणाः शरीरं विदमिष्यन्ति गङ्गाकूलमिव ऊर्मयः असुरैः वा त्वं यदि अवध्यो असि रावण उत्पाद्य सुमहद्वैरं जीवन् तस्य न मोच्यसे स ते जीवितशेषस्य राघवः अन्तकरः बलिः पशोः यूपगतस्य इव जीवितं तव दुर्लभं यदि पश्येत् स रामः त्वां रोषदीप्तेन चक्षुषा रक्षः त्वम् अद्य निर्दग्धः यथा रुद्रेण मन्मथः यः चन्द्रं नवसः भूमौ पातयेत् नाशयेत् वा सागरं शोषयेत् वापि स सीतां मोचयेतिह गत असुः त्वं गतश्रीकः गतसत्त्वः गतेन्द्रियः लङ्का वैदव्यसंयुक्ता त्वत्कृतेन भविष्यति न ते पापमिदं कर्म सुख उदर्कं भविष्यति या अहं नीता विना भावं पतिपार्श्वात् त्वया बलात् स हि देवरसंयुक्तः मम भर्ता महाद्युतिः निर्भयः वीर्यमाश्रित्य शून्ये वसति दण्डके सह ते वीर्यं बलं दर्पम् उत्सेकं च यथा तदाविधम् अपनेष्यति गात्रेभ्यः शरवर्षेण संयुगे यदा विनाशः भूतानां दृश्यते कालचोदितः तदा कार्ये प्रमाद्यन्ति नराः कालवशं गताः मां प्रदृश्य सते कालः प्राप्तो अयं राक्षस अधम आत्मनः राक्षसानां च वदाय अन्तःपुरस्य च स न शक्या यज्ञमध्यस्था वेदिः स्रग्भाण्डमण्डिता द्विजातिमन्त्रसम्पूता चाण्डालेन अवमर्दितुं तथा अहं धर्मनित्यस्य धर्मपत्नी दृढव्रता त्वया स्प्रष्टुं न शक्या अहं राक्षस अधम पापिना क्रीडन्ति राजहंसेन पद्मषण्डेषु नित्यशः हंसी सा तृणमध्यस्थं कथं द्रक्ष्येत मद्गुखं शीतं शरीरं निस्सज्ञं बन्ध वा घातयस्व वा न इदं शरीरं रक्ष्यं मे जीवितं वापि राक्षस न तु शक्यम् अपक्रोशं पृथिव्यां दातुम् आत्मनः एवमुक्त्वा तु वैदेही क्रोधात् स परुषं वचः रावणं जानकी तत्र पुनर्न उवाच किञ्चन सीताया वचनं श्रुत्वा परुषं रोमहर्षणं प्रत्युवाच ततः सीतां भयसन्दर्शनं वचः शृणु मैथिली मद्वाक्यं मासान् 12 भामिनी कालेन अनेन न अभ्येषि यदि मां चारुहासिनी ततः त्वां प्रातराशार्थं सूदाः चेत्स्यन्ति लेशशः इत्युक्त्वा परुषं वाक्यं रावणः शत्रुरावणः राक्षसीश्च ततः क्रुद्धः इदं वचनम् अब्रवीत् शीघ्रमेव हि राक्षस्यः विरूपाः घोरदर्शनाः दर्पम् अस्य अपनेष्यन्तु मांसशोणितभोजनाः वचनाद्येव ताः तस्य सुघोराः घोरदर्शनाः कृतप्राञ्जलयः भूत्वा मैथिलीं पर्यवारयन् स ताः प्रोवाच राजा असौ रावणः घोरदर्शनाः प्रचल्य चरण उत्कर्षैः धारयन् इव मेदिनी अशोकमनिका मध्ये मैथिली नीयताम् इति तत्र इयं रक्ष्यतां गूढं युष्माभिः परिवारिता तत्र येनां तर्जनैः घोरैः पुनः सान्त्वैश्च मैथिली आनयध्वं वशं सर्वाः वन्यां
राजवधूम् इव इति प्रतिसमादिष्टाः राक्षस्यः रावणेन ताः अशोकवनिकां जग्मुः मैथिलीं परिगृह्यतो सर्वकामुकफलैः वृक्षैः नानापुष्पफलैः वृता सर्वकालमदेश्चापि द्विजैः समुपसेविता सा तु शोकपरीताङ्गी मैथिली जनकात्मजा राक्षसी वशमापन्ना व्याघ्रीणां हरिणी यथा शोकेन मगताग्रस्ता मैथिली जनकात्मजा न शर्म लभते बीरुः पाशबद्धा मृगीयता न विन्दते तत्र तो शर्म मैथिली विरूपनेत्राभिः अतीव तर्जिता पतिं स्मरन्ती दयितं च देवरं विचेतना अभूत् भयशोकपीडिता इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 55 सर्गः। सीतारामाभ्यां नमः। प्रक्षिप्तः सर्गः। प्रवेशिताभ्यां सीतायां लङ्कां प्रति पितामहः तदा प्रोवाच देवेन्द्रं परितुष्टं शतक्रतुं त्रैलोक्यस्य हितार्थाय राक्षसामहिताय च लङ्कां प्रवेशिता सीता रावणेन दुरात्मना पतिव्रता महाभागा नित्यं चैव सुख एदिथा अपश्यन्ति च भर्तारं पश्यन्ति राक्षसी जनं राक्षसीभिः परिवृता भर्तृदर्शनलालसा निविष्टा हि पुरी लङ्का तीरे नदनदीपतेः कथं यास्यति तां रामः तत्रस्तां ताम् अनिन्दितां दुःखं सञ्चिन्तयन्ती सा बहुशः परिदुर्लभा प्राणयात्राम् अकुर्वाणा प्राणां त्यक्ष्यति असंशयं स भूयः संशयो जातः सीतायाः प्राणसंक्षये स त्वं शीघ्रमितः गत्वा सीतां पश्य शुभाननां प्रविश्य नगरीं लङ्कां प्रयच्छ हविः उत्तमम् एवमुक्तः अथ देवेन्द्रः पुरीं रावणपालिता आगच्छन् इन्द्रया सार्धं भगवान् पाकशासनः निद्रां च उवाच गच्छ त्वं राक्षसान् सम्प्रमोहय सा तथा उक्ता भगवता देवी परमहर्षिता देवकार्यार्थसिद्ध्यर्थं प्रमोहयत राक्षसान् एतस्मिन् अन्तरे देवः सहस्राक्षः शचीपतिः आससाद वनस्तां तां वचनं च इदमब्रवीत् देवराजो अस्मि भद्रं ते इह च अस्मि शुचिस्मिते अहं त्वां कार्यसिद्ध्यर्थं राघवस्य महात्मनः साहाय्यं कल्पयिष्यामि मा शुचः जनकात्मजे मत्प्रसादा समुद्रं सह तरिष्यति बलैः सह मया एव इह च राक्षस्यः मायया मोहिताः शुभे तस्माद् अन्नम् इदं सीते हविष्य अन्नम् अहं स्वयं सत्त्वं संगृह्य वैदेही आगतः सह निद्रया एतद् अस्यसि मद्हस्तात् न त्वां बाधिष्यते शुभे क्षुधा तृषा च दम्भोरु वर्षाणाम् ऐतैरपि एवमुक्तात् देवेन्द्रम् उवाच परिशङ्किता कथं जानामि देवेन्द्रं त्वाम् इहस्तं शचीपतिं देवलिङ्गानि दृष्टानि रामलक्ष्मणसन्निधौ तानि दर्शय देवेन्द्र यदि त्वं देवराट् स्वयं सीतया वचनं श्रुत्वा तथा चक्रे शचीपतिः पृथिवीं न अस्पृशत् पद्भ्याम् निमेक्षणानि च अरजः अम्बरधारी च न म्लानकुसुमस्तथा तं ज्ञात्वा लक्षणैः सीता वासवं परिहर्षिता उवाच वाक्यं रुदति भगवन् राघवं प्रति सह भ्रात्रा महाबाहुः दिष्ट्या मे श्रुतिमागतः यथा मे श्वशुरः राजा यथा च मिथिलाधिपः तथा त्वामद्य पश्यामि स नाथः मे पतिः त्वया तव आज्ञया च रे देवेन्द्र पयोभूतम् इदं हविः अशिष्यामि त्वया दत्तं रघूणां कुलवर्धनम् इन्द्रहस्तात् गृहीत्वा तत्पायसं सा शुचिस्मिता निवेदयत भर्त्रे सा लक्ष्मणाय च मैथिली यदि जीवति मे भर्ता सह भ्रात्रा महाबलः इदमस्तु तयोः भक्त्या तदा अशनात् पायसं स्वयम् इतीव तत्प्राश्य हविः वरानना जहोक्षुधा दुःखसमुद्भवं च तम् इन्द्रात् प्रवृत्तिम् उपलभ्य जानकी काकुस्तयोः प्रीतमना बभूव स चापि शक्रः त्रिदिवालयं तदा प्रीतः ययौ राघवकार्यसिद्धये आमन्त्र्य सीतां च ततो महात्मा जगामनिद्रासहितः स्वम् आलयम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे प्रक्षिप्तसर्गः। सीतारामाभ्यां नमः। 57 सर्गः। राक्षसं मृगरूपेण चरन्तं कामरूपिणं निहत्य रामः मारीचं तूर्णं पति न्यवर्तत तस्य संत्वरमाणस्य द्रष्टुकामस्य मैथिली
क्रूरस्वनः अथ गोमायुः विननाद अस्य पृष्ठतः स तस्य स्वरमाज्ञाय दारुणं रोमहर्षणं चिन्तयामास गोमायः स्वरेण परिशङ्कितः अशुभं वदमन्ये अहं गोमायुः वाष्यते यथा स्वस्ति स्यादपि वैदेह्याः राक्षसैः भक्षणं विना मारीचेन तु विज्ञाय स्वरमालक्ष्य मामकं विकृष्टं मृगरूपेण लक्ष्मणः शृणुयात् यदि स सौमित्रिः स्वरं श्रुत्वा तां च हित्वा अथ मैथिली तया एव प्रहितः क्षिप्रं मत्सकाशम् इह एष्यति राक्षसैः सहितैः नूनं सीतया ईप्सितः मदः काञ्चनश्च मृगः भूत्वा व्यपनीय आश्रमात्तु मां दूरं नीत्वा तमारीचः राक्षसः अभूत् शराहतः हा लक्ष्मण हतो अस्मि इति यद्वाक्यं व्याजहारः अपि स्वस्ति भवेत् द्वाभ्यां रहिताभ्यां मया वने जनस्थाननिमित्तं हि कृतवैरः अस्मि राक्षसैः निमित्तानि च घोराणि दृश्यन्ते अद्य बहूनि च इत्येवं चिन्तयन् रामः श्रुत्वा गोमायुनिस्वनं निवर्तमानः त्वरितः जगाम आश्रममात्मवान् आत्मनश्च अपनयनं मृगरूपेण रक्षसा आजगाम जनस्थानं राघवः परिशङ्कितः तं दीनमानसं दीनम् आसेदुः मृगपक्षिणः सव्यं कृत्वा महात्मानं घोरांश्च ससृजुः स्वरान् तानि दृष्ट्वा निमित्तानि महाघोराणि राघवः न्यवर्तत अथ त्वरितः जवेन आश्रमम् आत्मनः ततो लक्ष्मणम् आयान्तं ददर्श विगतप्रभं ततो अविदूरे रामेण समीयाय च लक्ष्मणः विषण्णः सन्विषण्णेन दुःखितः दुःखभागिना स जगर्हे अथ तं भ्राता दृष्ट्वा लक्ष्मणमागतं विहाय सीतां विजने वने राक्षससेविते गृहीत्वा च करं सव्यं लक्ष्मणं रघुनन्दनः उवाच मधुर उदर्कम् इदं परुषम् आर्तवत् अहो लक्ष्मण गर्ह्यं ते कृतं यत् त्वं विहाय तां सीतामिह आगतः सौम्य कच्चित् स्वस्ति भवेतिति न मे अस्ति संशयो वीर सर्वथा जनकात्मजा विनष्टा भक्षिता वापि राक्षसैर्वनचारिभिः अशुभानि एव भूयिष्ठं यथा प्रादुर्भवन्ति मे अपि लक्ष्मणसीतायाः सामग्र्यं प्राप्नुयामहे जीवन्त्याः पुरुषव्याघ्रसुताया जनकस्य वै यथा वै मृगसङ्गाश्च गोमायुश्चैव भैरवं पश्यन्ते शकुनाश्चापि प्रदीप्तम् अभितः दिशम् अपि स्वस्ति भवेत् तस्य राजपुत्र्या महाबल इदं हिरट्चो मृगसन्निकाशं प्रलोभ्य मां दूरम् अनुप्रयातं हतं कथञ्चित् महताश्रमेण स राक्षसः अभूत् म्रियमाण एव मनश्च मे दीनम् इह अप्रहृष्टं चक्षुश्च सव्यं कुरुते विकारम् असंशयं लक्ष्मण नास्ति सीता कृता मृता वा पति वर्तते वा इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 57 सर्गः सीतारामाभ्यां नमः 58 सर्गः स दृष्ट्वा लक्ष्मणं दीनं शून्यं दशरथात्मजः पर्यपृच्छत धर्मात्मा वैदेहीमागतं विना प्रस्थितं दण्डकारण्यं यामामनुजगामः क्व सा लक्ष्मण वैदेही यां हित्वा त्वमिह आगतः राज्यभ्रष्टस्य दीनस्य दण्डकान् परिधावतः क्व सा दुःखसहाया मे वैदेही तनुमध्यमा यां विना न उत्सहे वीर मुहूर्तमपि जीवितुं क्व सा प्राणसहाया मे सीता सुरसुतोपमा पतित्वम् अमराणां हि पृथिव्याश्चापि लक्ष्मण विना तां तपनीय आभां न इच्छेयं जनकात्मजा कञ्चित् जीवति वैदेही प्राणैः प्रियतरा मम कच्चित् प्रव्राजनं वीर न मे मिथ्या भविष्यति सीतानिमित्तं सौमित्रे मृते मयि गते त्वयि कच्चित् सकामा कैकेयी सुखिता सा भविष्यति सुपुत्रराज्यां सिद्धार्थां मृतपुत्रा तपस्विनी उपस्थास्यति कौसल्या कच्चित् सौम्येन कैकेयी यदि जीवति वैदेही गमिष्यामि आश्रमं पुनः संवृत्ता यदि वृत्ता सा प्राणां त्यक्ष्यामि लक्ष्मण यदि माम् आश्रमगतं वैदेही न अभिभाषते पुरः प्रहसिता सीता विनशिष्यामि लक्ष्मण ब्रूहि लक्ष्मण वैदेही यदि जीवति वा न वा त्वयि प्रवत्ते रक्षोभिः भक्षिता वा तपस्विनी सुकुमारी च बाला च नित्यं च अदुःखभागिनी मद्वियोगेन वैदेही व्यक्तं शोचति दुर्मनाः सर्वथा राक्षसा तेन जिह्मेन सुदुरात्मना
वदता लक्ष्मण इति उच्चैः तवापि जनितं भयं श्रुतश्च मन्ये वैदेह्या स स्वरः सदृशो मम त्रस्तया प्रेषितः त्वं च द्रष्टुं मां शीघ्रमागतः सर्वथा तो कृतं कष्टं सीतामुत्सृजता वने प्रतिकर्तुं नृशंसानां रक्षसां दत्तम् अन्तरं दुःखिताः करगातेन राक्षसाः पिशिताशनाः तैः सीता निगता घोरैः भविष्यति न संशयः अहो अस्मि व्यसने मग्नः सर्वथा रिपुनाशन किं तु इदानीं करिष्यामि शङ्के प्राप्तव्यम् ईदृशम् इति सीतां वरारोहां चिन्तयन्नेव राघवः आजगाम जनस्थानं त्वरया सह लक्ष्मणः विगार्हमाणो अनुजम् आर्तरूपं क्षुधाश्रमेण एव पिपासया च विनिश्वसन् शुष्कमुखः विषण्णः प्रतिश्रयं प्राप्य समीक्ष्य शून्यं स्वम् आश्रमं स प्रविगाह्य वीरः विहारदेशान् अनुसृत्य कांश्चित् एतत्तद् इत्येव निवासभूमौ प्रकृष्टरोमा व्यथितो बभूव इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 58 सर्गः सीतारामाभ्यां नमः 59तमः सर्गः अथ आश्रमात् उपावृत्तम् अन्तरा रघुनन्दनः परिप्रच्छ सौमित्रं रामः दुःखात् इदं वचः तमुवाच किमर्थं त्वमागतो अपास्य मैथिली यदा सा तव विश्वासात् वने विरहिता मया दृष्ट्वा एव अभ्यागतं त्वां मे मैथिलीं त्यज्य लक्ष्मण शङ्कमानं महत्पापं स यत्सत्यं व्यतितं मनः स्वरते नयनं सव्यं बाहुश्च हृदयं च मे दृष्ट्वा लक्ष्मणदूरे त्वां सीता विरहितं पति एवमुक्तस्तु सौमित्रिः लक्ष्मणः शुभलक्षणः भूयः दुःखसमाविष्टः दुःखितं रामम् अब्रवीत् न स्वयं कामकारेण तां त्यक्त्वा अहमिह आगतः प्रचोदितः तया एव अग्रैः त्वत्सकाशम् इह आगतः उग्रैः त्वत्सकाशम् इह आगतः आर्येण एव परिकृष्टं लक्ष्मण इति सुविस्वरं परित्राहि इति यद्वाक्यं मैथिल्याः तत्श्रुतिं गतं सा तम् आर्तस्वरं श्रुत्वा तव स्नेहेन मैथिली गच्छ गच्छ इति मामाशु रुदति भयविक्लवा प्रचोद्यमानेन मया गच्छ इति बहुशः तया प्रत्युक्ता मैथिली वाक्यमिदं तत् प्रत्यय अन्वितं न तत्पश्यामि अहं रक्षकः यदस्य भयमावहेत् निर्वृता भव नास्ति एतत् केनापि एतत् उदाहृतं विगर्हितं च नीचं च कथम् आर्यः अभिदास्यति त्राहि इति वचनं सीते यः त्रायेत त्रिदशानपि किं निमित्तं तु केनापि भ्रातुः आलम्ब्य मे स्वरं विस्वरं व्याहृतं वाक्यं लक्ष्मण त्राहि मामिति राक्षसेन ईरितं वाक्यं त्रासा त्राहि इति शोभने न भवत्या व्यथा कार्या कून् नारी जनसेविता अलं विक्लवतां गन्तुं स्वस्था भव निरुत्सुका न च अस्ति त्रिषु लोकेषु पुमान्यो राघवं रणे जातः वा जायमानो वा संयुगे यः पराजयेत् अजेयः राघवः युद्धे देवैः शक्रपुरोगमैः एवमुक्ता तु वैदेही परिमोहितचेतना उवाच अश्रूणि मुञ्चन्ति दारुणं मामिदं वचः भावः मयि तव अत्यर्थपाप एव निवेशितः विनष्टे भ्रातरि प्राप्तुं न च त्वं माम् अवाप्स्यसे संकेतात् भरतेन त्वं रामं सम् अनुगच्छसि क्रोशन्तं हि यथा अत्यर्थं न येनम् अभ्यपद्यसे रिपुः प्रच्छन्नचारी त्वं मदर्थम् अनुगच्छसि राघवस्य अन्तरं प्रेप्सुः तथा येनं न अभिपद्यसे एवमुक्तस्तु वैदेह्या संरब्धः रक्तलोचनः क्रोधात् प्रस्फुरमाण ओष्ठः आश्रमात् अभिनिर्गतः एवं ब्रुवाणं सौमित्रं रामः सन्तापमोहितः अब्रवीत् दुष्कृतं सौम्य तां विना त्वम् इह आगतः जानन्नपि समर्थं मां रक्षसाम् अपवारणे अनेन क्रोधवाक्येन मैथिल्याः निर्गतो भवान् न हि ते परितुष्यामि त्यक्त्वा यद् असि मैथिली क्रुद्धायाः परशं श्रुत्वा श्रिया यत् त्वम् इह आगतः सर्वथा तु अपनीतं ते सीतया यत् प्रचोदितः क्रोधस्य वशमागम्य न अकरोः शासनं मम असौ हि राक्षसः शेते शरेण अभिगतः मया मृगरूपेण येन अहम् आश्रमात् अपवाहितः विकृष्य चापं परिदाय सायकं सलीलबाणेन च ताडितो मया मार्गीं तनुं त्यज्य च विक्लवस्वरः बभूव केयूरधरः स राक्षसः शराहतेन एव तद् आर्तया गिरा स्वरं मम आलम्ब्य
सुदूरशुश्रवम् उदाहृतं तद्वचनं सुदारुणं त्वमागतः येन विहाय मैथिली। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 19षष्टितमः सर्गः। सीतारामाभ्यां नमः। षष्टितमः सर्गः। वृषम् आव्रजमानस्य तस्य अधो वामलोचनं प्रास्फुरत् च अस्खलत् रामः वेपतुश्च अस्य जायते। उपालक्ष्य निमित्तानि सः अशुभानि मुहुर्मुहुः अपि क्षेमं तु सीतायाः इति वै व्याजहारः। त्वरमाणः जगाम अतः सीतादर्शनलालसः शून्यम् आवसतं दृष्ट्वा बभूव उद्विग्नमानसः। उद्भ्रमन् इव वेगेन विक्षिपन् रघुनन्दनः तत्र तत्र उडजस्थानम् अभिवीक्ष्य समन्ततः ददर्श पर्णशालां च सीतया रहितां तदा श्रिया विरहितां ध्वस्तां हेमन्ते पद्मिनीमिव रुदन्तमिव वृक्षैः च ग्लानपुष्पमृगद्विजं श्रियाविहीनं विध्वस्तं संयुक्तं वनदैवतैः विप्रकीर्ण अजिनकुशं विप्रविद्धभृसिकटं दृष्ट्वा शून्य उटजस्थानं विललाप पुनः पुनः। हृता वा नष्टा वा भक्षिता वा भविष्यति निलीनापि अथवा बीरुः अथवा वनमाश्रिता गता विचेतुं पुष्पाणि फलानि अपि च वा पुनः अथवा पद्मिनीं याता जलार्थं वा नदीं गता यत्नान् मृगयमाणस्तु न आससादवने प्रिया शोकरक्ते क्षणः श्रीमान् उन्मत्त इव लक्ष्यते। वृक्षाद् वृक्षं प्रधावन् स गिरिंश्चापि नदीनदं बभ्राम विलपन् रामः शोकपङ्क अर्णवप्लुतः अस्ति कच्चित् त्वया दृष्टा सा कदम्ब प्रिया कदम्ब यदि जानीषे शंस सीतां शुभाननां स्निग्धपल्लवसङ्काशां पीतकौशेयवासिनी शंस्व यदि सा दृष्टा बिल्व उपमस्तनी अथवा अर्जुन शंस त्वं प्रियां ताम् अर्जुनप्रिया जनकस्य सुता तन्वी यदि जीवति वा न वा ककुभः ककुबोरुं तां व्यक्तं जानाति मैथिली लता पल्लवपुष्पाढ्यः भातिः एष वनस्पतिः भ्रमरैः उपगीतश्च यथा ध्रुवबरः हि असि एष व्यक्तं विजानाति तिलकप्रिया अशोक शोक अपनुद शोक उपहतचेतनं त्वन्नामानं कुरु क्षिप्रं प्रिया सन्दर्शनेन मां यदि ताळ त्वया दृष्टा पक्वताळ उपमस्थनी कथयस्व वरारोहां कारुण्यं यदि ते मयि यदि दृष्टा त्वया जाम्बूनदसमप्रभा प्रियां यदि विजानासि निःशङ्क कथयस्व मे अहो त्वं कर्णिकार अद्य पुष्पितः शोभसे वृषं कर्णिकार प्रियां साध्वीं शंस दृष्टा यदि प्रिया चूत नीप महासालान् पनसान् कुर्वान् दवान् दाडिमान् अपि तान् गत्वा दृष्ट्वा रामः महायशाः बकुलान् अथ पुन्नागान् छन्दनान् केतकांस्तथा पृच्छन् रामः वने भ्रान्त उन्मत्त इव लक्ष्यते अथवा मृगशावाक्षी मृग जानासि मैथिली मृग विप्रेक्षणी कान्ता मृगीभिः सहिता भवेत् गजनासोरु यदि दृष्टा त्वया भवेत् तां मन्ये विदितां तुभ्यम् आख्याहि वरवारण शार्दूल यदि सा दृष्टा प्रिया चन्द्रनिबाणना मैथिली मम विस्रब्धः कथयस्व न ते भयं किं दावसि प्रिये नूनं दृष्टासि कमलेक्षणे वृक्षैः आच्छाद्य च आत्मानं किं मां न प्रतिभाषसे। तिष्ठ तिष्ठ वरारोहे न ते अस्ति करुणामयी न अत्यर्थं हास्यशीलासि किमर्थं माम् उपेक्षसे पीतकौशेयकेनासि सूचितावरवर्णिनी दावन्ती अपि मया दृष्टा तिष्ठ यदि अस्ति सौहृदं नैव सा नूनम् अथवा हिंसिता चारुहासिनी कृष्णं प्राप्तं नमां नूनं यथा उपेक्षितुमर्हति व्यक्तं सा भक्षिता बाला राक्षसैः पिशिता शनैः विभज्य अङ्गानि सर्वाणि मया विरहिता प्रिया नूनं तत्शुभदन्तोष्ठं सुनासं शुभकुण्डलं पूर्णचन्द्रनिवं गरस्थं मुखं निष्प्रभतां गतं सा हि चम्पकवर्णाभा ग्रीवा ग्रैवेक उचिता कोमला विलपन्त्याः तु कान्ताया भक्षिता शुभा नूनं विक्षिप्यमाणौ तौ बाहू पल्लवकोमलौ भक्षितौ वेपमान अग्रौ
सुहस्त आभरण अंगदौ मया विरहिता बालां रक्षसां भक्षणाय वै सार्थेन एव परित्यक्ता भक्षिता बहुबान्धवा हा लक्ष्मण महाभागो पश्यसे त्वं प्रियां क्वचित् हा प्रिये क्व गता भद्रे हा सीते इति पुनः पुनः इत्येवं विलपन् रामः परिधावन् वनात्मनं क्वचिद् उद्भ्रमते वेगात् क्वचित् विभ्रमते बलात् क्वचित् मत्त इव आभाति कान्त अन्वेषण तत्परः स वनानि नदीः शैलान् गिरिप्रस्रवणानि च काननानि च वेगेन भ्रमति अपरिसंस्थितः तदा स गत्वा विपुलं महद्वनं परीत्य सर्वं तु अथ मैथिलीं प्रति अनिष्ठित आशः स चकारमार्गेण पुनः प्रियायाः परं परिश्रमम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे षष्ठीतमः सर्गः। सीतारामाभ्यां नमः।